ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहय नमः ॐ पौत्रिण्यै नमः ॐ शवाय नमः ॐ वार्तालयै नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराय नमः ॐ पौत्रिण्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यय नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहे नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्तालयै नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराय नमः ॐ पौत्रिण्यै नमः ॐ शवाय नमः ॐ वार्तालयै नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराय नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताल्यय नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहे नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताल्यय नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहय नमः ॐ पौत्रिण्यै नमः ॐ शवाय नमः ॐ वार्तालयै नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहे नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताल्यय नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहय नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताल्यय नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहय नमः ॐ पौत्रिण्यै नमः ॐ शिवाय नमः ॐ वार्ताल्यय नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः ॐ पञ्चम्यै नमः ॐ दण्डनादाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराहय नमः ॐ पौत्रिण्यै नमः ॐ शय नमः ॐ वार्तालयै नमः ॐ महासेनाय नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञ नमः